ओम श्री गणेशाय नमः। अथ श्री शनैश्चर स्तोत्र विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गोकलिकाक्ष्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं
भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् श्रीहनुमत्ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा तिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः जेक्षलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरभ्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेहजातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं हृदुत्सकुत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः नेत्राङ्गनन्दधरणी वत्सरेऽङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवं कृतं विनियोगः ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां
तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानेर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्न प्रणतोऽस्मि दिवाकर दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गोकलिकाक्ष्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं
तं केतुं प्रणमाम्यहम्। श्री हनुमत्ताण्डवस्तोत्रम् वन्दे सिन्दूरवर्णाभम् लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं। सुशङ्कितं सुकण्ठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा तिनाथ आपशं तदा स रामदूत आश्रयः। सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः जेक्षणक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरभ्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेह जातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं। विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महा सहायतायया द्वयोर्हितं हृदुत्सकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम्। इमं स्तवं कुजेह्नियः पठेत् सुतेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवङ्गराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः। नेत्राङ्गनन्दधरणी वत्सरेऽङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवं कृतं। विनियोगः ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि
पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गोकलिकाक्ष्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं श्रीहनुमत्ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं
सुशंकितं सुकंठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवंगनाथ भाषितं निशम्य वानरा तेनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः जेक्षलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरभ्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेह जातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृतामः सहायता यया द्वयोर्हितं हृदुत्सकुत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुतेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवंगराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः नेत्रांगनन्दधरणी वत्सरेऽङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवं कृतं विनियोगः ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय
अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकर। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गोकलिकाक्ष्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। श्रीहनुमत्ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं। सुशङ्कितं सुकण्ठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा तिनाथ आपशं तदा स रामदूत आश्रयः। सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः जेक्षणक्ष्मणौ समे शिवं करोत्वरम्।
सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरव्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेहजातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृता महा सहायतायया द्वयोर्हितं हृदुत्सकुत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवंगराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः नेत्रांगनन्दधरणी वत्सरेऽङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवं कृतं विनियोगः ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च
पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गोकलिकाक्ष्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं श्रीहनुमत्ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा तिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः जेक्षणक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरभ्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेहजातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं
गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृता महा सहायतायया द्वयोर्हितं हृदुत्सकुत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवंगराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः नेत्रांगनन्दधरणी वत्सरेऽङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवं कृतं विनियोगः ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीनवग्रह स्तोत्र जपाकुसुम संकाशं काश्यपेयं महाद्युतिं
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाक्ष्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं श्रीहनुमत्ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि योगितं वचस् त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा तिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुगममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदजः ज्येष्ठलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसरभ्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्रशास्य वासनाशकृत विभीषणेन सख्यकृद्विदेहजातितापहृत सुकण्ठकार्यसाधकं नमामि यातुधातकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं हृदुत्सकुत्यतः
सुकंठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रद्रुतो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसंपदः प्लवंगराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुत्स्यः नेत्रांगनंदधरणी वत्सरेंगवासरे लोकेश्वराख्य भट्टेन हनुमत्तांडवं कृता।